ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्मविद्या सम्प्रदायकर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति ईश्वरो गुरुरात्मेति मूर्तिभेदभावो भेदविभागि सकलं भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। श्लोकानाम् उच्चारणं कुर्मः। 22तमः श्लोकतः। उपेक्ष्य नामरूपे द्वे उपेक्ष्य नामरूपे द्वे दानन्दतत्परः सच्चिदानन्दतत्परः समाधिं सर्वदा कुर्यात् समाधिं सर्वदा कुर्यात् हृदयेवाथवा बहिः हृदयेवाथवा बहिः सविकल्पो निर्विकल्पः सविकल्पो निर्विकल्पः समाधिर्द्विविधो हृदि समाधिर्द्विविधो हृदि शब्दानुवेदेन दृश्यशब्दानुवेदेन सविकल्पः पुनर्द्विधा सविकल्पः कामाद्याश्चित्तगादृश्याः साक्षित्वेन चेतनम् ध्यायेत् दृश्यानुविद्धोऽयम् समाधिः सविकल्पकः असङ्गः सच्चिदानन्दः स्वप्रभोद्वैतवर्जितः अस्मीति शब्दविद्धोऽयम्
समाधिः सविकल्पकः समाधिसविकल्पकः त्वम् एतस्मिन् प्रकरणे यत्र ध्यानप्रक्रिया इदानीं निर्दिशति आचार्यः तत्र आदौ उक्तं यत् नाम रूपम् इति एतद्द्वयम् उपेक्ष्य समाधिं प्राप्तुम् अर्थात् स्वस्य आत्मनः स्वरूपावस्थानं प्राप्तुम् आत्मनः स्वरूपावस्थानम् एव समाधिरस्ति आत्मनि स्थितिः तदर्थं तत् प्राप्तुं तत्परता भवेत् अतः तद्यत् प्राप्तव्यं तदस्ति सच्चिदानंद स्वरूपम् इति प्राप्तुं तदेव अतः सच्चिदानंद स्वरूपः अहम् इति एतद् मम रूपं प्राप्तुं तत्परतया तस्मिन् कार्ये संलग्नता आवश्यकी अतः तत्परः सन् हृदये अथवा बहिः यतोहि अंतःकरणानि सन्ति बाह्यकरणानि सन्ति बाह्यकरणानाम् उपयोगः बहिः अंतःकरणानाम् उपयोगः अन्तः उभयत्र विषयाः भवन्ति तस्मात् श्रूयते महोदय? श्रूयते आम् दृश्यते अपि आम् दृश्यते। अस्तु अंतःकरणं बाह्यकरणमिति उभयत्र एतानि करणानि विषयानां संग्रहं कुर्वन्ति अतः विषयानां संग्रहः एषः यः अस्ति सः समापनीयः भवति एतदर्थं समाधिनिमित्तम् उभयत्र प्रयासः आवश्यकः भवति अतः अत्र सूच्यते अन्तः अथवा बहिः एतदर्थं भेदः अत्र निर्दिष्टः पुनः समाधिः सविकल्पकः निर्विकल्पकः इति द्विधा उच्यते सविकल्पो निर्विकल्पः समाधिः द्विविधा हृदये अथवा बहिः उभयत्र सविकल्पकः यदा उच्यते तदा जगतः सर्वान् विषयान् आधारीकृत्य यतोहि विकल्पः इत्युक्ते जगतेव तया दृष्ट्या यदा विवेचनं क्रियते जगतः विषयान् अधिकृत्य तदाधारीकृत्य यदा प्रयासः क्रियते तत्र चित्तस्य एकाग्रता आनीयते एतान् अंशान् अधिकृत्य अत्र उक्तं सविकल्पकः समाधिः सविकल्प समाध्यन्तर्गतमेव भवति ईश्वरस्य उपासकस्य
इष्टदेवस्य ध्यानम् नेत्रे निमील्य वहा तदेकाग्रतया पूजा ईश्वर प्राप्ति ईश्वरस्य धाम्नः प्राप्ति यथा वैकुंठधाम इत्यादीनां प्राप्तिः एतत् सर्वं सगुण अंतर्गतमेव भवति। ईश्वरस्य यत् परमात्म स्वरूपम् अस्ति चैतन्यं ब्रह्म स्वरूपम् तस्य प्राप्तिः इत्युक्ते तद अहमेव इति। एवं यदा ध्यानं तावत् पर्यन्तं नयति तदा तत्र अक्रिय आत्मस्वरूपावस्थानं भवति। सर्वगुण रहित सर्वविकल्प रहित आत्मस्वरूपावस्थानं भवति। तदवस्थानम् एव निर्विकल्पकम् इति उच्यते यत्र विकल्पाः केऽपि न भवन्ति इति। एवं एतया बुद्ध्या अत्र सविकल्पकः निर्विकल्पकः इति उच्यते। अन्ततो गत्वा आत्मस्वरूपावस्थानं तु निर्विकल्पकावस्थानम् एव अस्ति। एतदर्थं स्वाभाविकतया ततः एव प्रारंभः क्रियते। अतः ध्यानस्य सूक्ष्मतया वर्णनं कुर्वन् प्रथमतया हृदयदेशे सविकल्पकः यः समाधिः अस्ति तत्र दृश्यानि अधिकृत्य तथा च शब्दान् अधिकृत्य द्विधा समाधिः उक्तः। दृश्य अनुविद्धः समाधिः शब्द अनुविद्धः समाधिः अतः दृश्यानुविद्धः शब्दानुविद्धः इति। तेषु हृदयदेशे प्रथमः समाधिः उक्तः दृश्यानुविद्धः इति। यत्र अस्माभिः सम्यक्तया विचारितम् अयं समाधिः कथम् आरभ्यते इति। अत्र आचार्यः प्रप्रथमं दृश्यानुविद्ध समाधिम् अधिकृत्य एव वदन्नस्ति। यतो हि ध्यान निमित्तम् अस्माभिः प्रप्रथमं किं क्रियते नेत्रे निमील्य उपविश्यते। नेत्रे उद्घाट्य पश्यामः चेत् बाह्यं जगत् अस्ति। नेत्रे निमील्य पश्यामः चेत् आन्तर्जगत् भवति। अतः अन्तः यत् किमपि जगत् अस्ति मनसः बुद्धेः यत् जगत् अस्ति चित्ते यत् किमपि व्याप्तमस्ति स्थितमस्ति स्मरणे स्थितमस्ति तत्सर्वं जगतेव। पुनः चित्तम इत्यादिकं यदस्ति तदपि जगतेव। अतः अन्तः विद्यमानं यदस्ति तत्सर्वं प्रथमम् आगच्छति। यतो हि ध्यानं कुर्मः इति कथने सति एव नेत्रे निमील्य उपवेशनस्य प्रारम्भः भवति। अतः यस्मात् ध्यानस्य प्रारम्भः भवति ततः एव आचार्यः उपदेशस्य आरम्भं करोति। अन्यथा शब्दानुविद्ध समाधिमपि वक्तुं शक्नोति स्म, परन्तु प्रप्रथमं दृश्यानुविद्ध समाधिं वदति। दृश्यानुविद्ध समाधि यदा क्रियते तदा तत्र एव शब्दानामपि आश्रयद्वारा तत्वस्थितिं प्राप्तुं प्रयासः क्रियते। अतः द्वितीय समाधि रूपेण हृदय देशे द्वितीय समाधि रूपेण शब्दानुविद्ध समाधि उच्यते। एवं क्रमेण अस्माकम् अभ्यासः भवति। एतस्मात् कारणात् तत्र क्रमेण आचार्यः अस्मान् सूचयति। एवं यदा नेत्रे निमील्य उपविशति तदा एवं अन्तः
भविष्यति। नेत्र निमीलनानन्तरम् उपवेशनानन्तरं बहवः विषयाः, बहवः चित्तदृश्याः, चित्ते स्थिताः दृश्याः, बहवः संस्काराः ते तत्र आगमिष्यन्ति। तेषां दर्शनम् अंतश्चक्षुद्वारा भविष्यति। अतः तस्मिन् विषये कथं विचारः करणीयः इति विस्तृतं प्रथम समाधौ दर्शितम्। तत्र प्रथमः समाधिः सविकल्पकः हृदयदेशे यः दृश्यानुविद्धः इति उक्तः अस्माभिः, सः समाधिः दृष्टः, विचारितः कथं करणीयमिति। पश्चात् हृदयदेशे एव द्वितीयः समाधिः शब्दानुविद्धः समाधिः इति। तस्मिन् विषये अस्माभिः श्लोकस्य सामान्यः अर्थः दृष्टः आसीत्। असङ्गः इति एकं पदं, सच्चिदानन्दः इति एकं पदं, स्वप्रभः इति एकं पदं, द्वैतवर्जितः इति एकं पदम्। एवं एतानि सर्वाणि विशेषणानि सन्ति। अहम् अस्मि इति क्रियापदेन अहम् इति कर्तुः अध्याहारः क्रियते। अहम् अस्मि अर्थात अहं कीदृशः अस्मि, असंगः अस्मि, सच्चिदानन्दः अस्मि, स्वप्रभः अस्मि, द्वैतवर्जितः अस्मि। उपनिषत्सु अथवा एतेषु सर्वेषु शास्त्रेषु, वेदांत शास्त्रेषु सदा सर्वदा आत्मनः स्वरूप वर्णनं क्रियते। तत्र एते सर्वे शब्दाः अस्माकं कृते बहुश्रुतशब्दाः सन्ति। कः अर्थः इति वयं जानीमः, तथापि एकवारं स्वाभाविकतया किञ्चित् विचारयामः। अहम् असङ्गः अस्मि इति। अत्र अवधानं करणीयं, देहं स्वीकृत्य, उपाधिं स्वीकृत्य असंगता न सिद्ध्यते। यदा तादात्म्यम् अधिकृत्य वयं भवामः तदा अहं स्त्री वा अहं पुरुषः वा इति भवति। अहं स्त्री अस्मि इति, अहं पुरुषः अस्मि इति यदा अस्माकं बोधः भवति तदा पुरुषव्यवहारः स्त्रीव्यवहारः स्वाभाविकतया देहेन सह तिष्ठति। अतः देहतादात्म्यं प्राप्य अहं स्त्री चेत स्त्रीव्यवहारः भवति, पुरुषव्यवहारः भवति। एवं चेत व्यवहारः संगं विना न संभवति। अतः अहम् असंगः इति तत्र न सिद्ध्यति। यदा तादात्म्यमस्ति, देहेन्द्रिय मनोबुद्धि इत्यादिभिः सह तादात्म्यमस्ति, अतः देहधर्माः तत्र निश्चयेन मम एव धर्माः इति भविष्यन्ति। देहधर्मः इत्युक्ते यथा स्त्री इति उक्तं तथैव अस्माकं यस्मिन् कुले जन्म तत्कुलं तेन सह सम्बद्धं भवति। देहस्य वर्णः अपि, देहस्य सुन्दरता, देहस्य सर्वे विषयाः, तथैव इन्द्रियधर्माः। इन्द्रियधर्माः इत्युक्ते नेत्रे स्तः, श्रोत्रे स्तः, एवं सर्वाणि इन्द्रियाणि सन्ति। अतः
ने, नेत्रे स्तः अर्थात नेत्रद्वयमस्ति, श्रोत्रद्वयमस्ति, एवमेव अन्यानि सर्वाणि इंद्रियाणि सन्ति। अतः तेषां तेषां सर्वेषामपि इंद्रियाणां पटुता मंदता तदधिकृत्य अहम बुद्धिमान इत्युक्ते बुद्धिमधिकृत्य अहम बुद्धिमान अथवा मंदबुद्धिः, मनः अधिकृत्य अहम सुखी दुखी अथवा विचारं कुर्मः तदनुसारं तदधिकृत्य विवेकी अविवेकी, यथा मनः बुद्धिमधिकृत्य एते धर्माः आगच्छन्ति तथैव इन्द्रियाणि अधिकृत्य अहम् अन्धः अहं मूकः अहं बधिरः, एवं एते सर्वे अंशाः तत्र आगच्छन्ति उपाधिम् अधिकृत्य एव। परन्तु यथा उपनिषत्सु शास्त्रेषु ब्रह्मणः आत्मनः परमात्मनः स्वरूपवर्णनं क्रियते, तथा यदा चिन्तयामः तदा अयं परमात्मा अर्थात एतत् ब्रह्म इयं चितिः कथं वर्तते, कदापि कस्मिन्नपि काले केनापि सह संगः न भवति। देहस्य जन्म अस्ति, देहस्य संगः अस्ति, परमात्मनः न तु जन्म अस्ति न च संगः अस्ति। इंद्रियाणाम् उत्पत्तिः अस्ति, सूक्ष्मदेहः स्थूलदेहः इति भिन्न भिन्न रूपेण वक्तुं शक्यते, परन्तु परमात्मा न तथा स्थूलतां प्राप्नोति, येन पुनः सूक्ष्मता इति तदर्थम् उच्येत तदर्थमुच्यते, तदर्थं वक्तुं शक्नुयाम इति। अतः परमात्मा स्वरूपतः असंगः एव अस्ति, यतो हि अद्वयः अस्ति, एकः अस्ति। तस्मात् न तु परमात्मनः जन्म न तु परमात्मनः मरणं, यतो हि विकाराः न सन्ति। परमात्मा स्वयं अकर्ता अस्ति, अभोक्ता अस्ति। एवं परमात्मनः स्वरूपवर्णनं क्रियते। एतत् ब्रह्म परमात्मा एव उपाधितया यदा अवलोक्यते तदा तदेव ईश्वरः जीवः एवं भिन्न भिन्न रूपेण अयं परमात्मा एव इति अस्माभिः शास्त्रेषु पूर्वं दृष्टमस्ति। उपनिषत्सु अपि एतस्मिन् विषये विचारितमस्ति। अतः परमात्मनः स्वरूपम् अधिकृत्य एव यदा यथा उच्यते तत् त्वम् असि इति वेदवाक्यं महावाक्यमस्ति। तत् त्वम् असि, तदर्थात् तत् ब्रह्म चैतन्यं त्वम् अर्थात जीवरूपेण यदात्मानं त्वं चिन्तयसि तत्त्वं त्वं तदेव अस्ति, तद् ब्रह्म एव अस्ति। इत्युक्ते त्वम् इव दृश्यमानं तादृशं किमपि नास्ति। एतत्तु केवलं मायोपाधिकमस्ति, माया द्वारा प्राप्तमस्ति, मायायाः कार्यमस्ति। अतः मायोपाधिकत्वेन ईश्वरः, मायायाः कार्यत्वेन अविद्योपाधित्वेन जीवः इति उच्यते, नान्यतिति। अतः असंगता इति स्वरूपस्य तत्र तस्मात् अस्माभिः अवबुध्यते। ध्यान समये निरन्तरम् अस्माकं स्वरूपतः, यद्यपि स्वरूपचिन्तनं करणीयमस्ति, परन्तु स्वरूपतः
संस्कारवशात् अनात्म स्वरूपं प्रति गमनं भवति। अतः यदा यदा अनात्म स्वरूपं प्रति गमनं भवति तदा तदा स्वरूपस्य स्मरणं करणीयं भवति। अनात्म स्वरूपं प्रति गमनम् इति दृश्यानुविद्धं भविष्यति। स्वरूपं प्रति निरन्तरं चिन्तनम् इति शब्दानुविद्धं भविष्यति। यतः तत्र शब्दसाहाय्येन मनसि शब्दः व्यक्तः वा अव्यक्तः वा मनसि अपि शब्दोच्चारणं क्रियते। अतः मनसि स्फुटतया अथवा अस्फुटतया यथापि उच्चारणं कुर्मः तदा तत्र यदा यदा सांसारिक विषयेषु संगता प्राप्यते, उदाहरणं यथा संगतायां कदाचित् संबंध संगता आगच्छति। पुत्रः इदानीं प्रातः काले ध्यानं कुर्वन् अस्ति, पुत्रस्य विद्यालयगमनस्य समयः भवति, प्रातः तेन शीघ्रम् उत्थातव्यं भवति, उत्थितवान् वा इति मनसि विकल्पः अभवत्। तत्र तस्मिन् समये संगता अस्ति, अतः विचारः करणीयः भवति। अहं कः इति विचारेण यदा स्वरूप विचारः क्रियते तदा अहं तु असंगोऽस्मि, मम तथा संगः नास्ति। परिवारः, पुत्रः इत्यादिकं सर्वं तु औपाधिकं देह संबद्धमस्ति। अज्ञानावस्थायाम् एतत् मया विचार्यते क्रियते स्म। इदानीं यदा अहं विचारं करोमि तदा अहम् असंगोऽहम्। तथैव अन्य विषयेषु अपि यथा सम्बन्धान् अधिकृत्य तथैव अन्य धर्मान् अधिकृत्य अपि कस्यचित् विषयस्य इच्छा वा प्राप्तेः वा तद्विषये यदि संकल्पना आगच्छति तर्हि तस्मिन् समये अपि वयं स्वरूपं स्मरामः, तदा असंगोऽहम्। असंगः इति उपलक्षणम् अस्ति। एतत् पदमधिकृत्य यदि कर्म विषये आगच्छति तर्हि नाहं कर्ता, यदि भोग विषये आगच्छति तर्हि नाहं भोक्ता, यदि दृश्य विषयं प्रति आगच्छति चेत् यथा पूर्वं साक्षित्वेन दृश्यं केवलं पश्यामः स्म, दृश्यानि गच्छन्ति आगच्छन्ति गच्छन्ति आगच्छन्ति, अहं तु द्रष्टा, न दृश्यानां प्रभावः। इदानीं किं? नाहं द्रष्टा, अहं द्रष्टापि नास्मि। एवं नाहं द्रष्टा इति अद्रष्टु स्वरूपं प्रति आगन्तव्यमस्ति। इदानीं एषः यः द्वितीयः समाधिः अस्ति, एषः समाधिः बहु महत्वपूर्णः भवति निर्विकल्पक समाधिं प्रति नेतुम्। एतदेव अस्ति सोपानम्। अतः अद्रष्टु स्वरूप बोधस्य कृते अहं द्रष्टा अपि नास्मि, अहं कर्ता अपि नास्मि इति निरन्तरं स्मरणं तत्र स्वस्य स्वरूपस्य कृते यदा भवति तदा एव तस्य आत्मस्वरूपावस्थानं प्राप्यते। अतः यदा यदा ध्यान समये एवं भावाः आगच्छन्ति तदानीं मम स्वरूपः इति एतावता अहं साक्षी इति चिन्तयामि स्म। इदानीं सः अयं साक्षी इत्युक्ते कः? सः अयं साक्षी इत्युक्ते साक्षात् ब्रह्म चैतन्यम् एव। अतः तदेव साक्षात् ब्रह्म चैतन्यं यत् अहं साक्षी इति दृश्यानां चिन्तयामि स्म तदेव अहम्। अतः इदानीं साक्षी भावः अपि
त्याज्यः त्यक्तव्यः। इदानीं केवलं ब्रह्म एव, चैतन्यमेव। साक्षि भावतः परिवर्तनं चैतन्य भावः, परमात्म भावः। अन्ततो गत्वा भावः अपि किमस्ति? द्वैतमेव अस्ति। अतः भावस्यपि त्यागः भवति। अन्ततो गत्वा चैतन्य मात्रमेव। भावः इत्युक्ते यदा अस्माभिः चिन्त्यते अहं पुरुषः, अहं ब्राह्मणः, अतः ब्राह्मण भावः, पुरुष भावः, क्षत्रियः क्षत्रिय भावः, स्त्री स्त्री भावः इति भावः भवति। अनन्तरं यदा देहस्यपि त्यागः भवति, नाहं देहः इति, यदा अहं देहः न इति भावः भवति, तदा देहस्य त्यागभावः इत्युक्ते स्त्रीभावः गतः, पुरुषभावः गतः, ब्राह्मणभावः गतः, क्षत्रियभावः गतः, देहभावः गतः। देहभावः गतः इत्युक्ते देहरहितः, नाहं देहः इति भावः। अतः देहभावगमनानन्तरं किं भवति? तत्र पुनः अहं ब्रह्मास्मि इति भावः आगच्छति। यदा तत्त्वमसि इति बोधेन अहं ब्रह्मास्मि इति भावः आगतः। अतः ब्रह्मभावः अपि वृत्तिः एव अस्ति, तदेव उच्यते ब्रह्माकार वृत्तिः। अतः स्वरूप विषये चिन्तनम् अहमसंगः इति इत्युक्ते नेत्रे निमील्य ध्यानावस्थायां ब्रह्माकार वृत्तिः तत्र उत्पद्यते, ब्रह्माकार वृत्तिः उत्पद्यते। तन्मध्ये यदा यदा अन्या काचित् वृत्तिः आगच्छति तदा सा वृत्तिः अपसारणीया विवेकद्वारा। अतः तां वृत्तिं दूरीकर्तुम् अथवा ताः वृत्तिः दूरीकर्तुम् एव अत्र उपायाः निर्दिश्यन्ते। एवं मनसि यदा आगच्छति, यः ध्यानं करोति देहः अस्ति, कदाचित् देहस्य समाप्तिः भविष्यति, एवमपि विचाराः सन्ति। अतः तेन विचारेण स्वरूपतः अहं कः अस्मि? अहं सत्स्वरूपः अस्मि, अहं चित्स्वरूपः अस्मि, अहम् आनन्दस्वरूपः अस्मि। अतः यदा यदा दुःखभावः आगच्छति, कष्टभावः आगच्छति, तदा तदा किम्? आनन्दस्वरूपोऽहम्, सुखस्वरूपोऽहम्। यदा यदा अपूर्णता अनुभूयते इत्युक्ते किमपि आवश्यकमिति भवति, तदा पूर्णोऽहम्। यतोहि ब्रह्म चैतन्यं परमात्मा तु पूर्णः, तदेव अहम्। अतः अहं पूर्णः, पूर्णोऽहम्। यदा यदा अनात्मधर्माणां ये केऽपि भावाः आगच्छेयुः, तदा तदा तदनुकूलं व्यवहारः, तदनुकूला वृत्तिः अस्माकं भवेत्। एतदर्थम् एते शब्दाः, एतानि एकैकपदानि ध्यानावस्थायां यदा यदा भावाः आगच्छन्ति, दृश्यानां विषये आगच्छन्ति, साक्षी इति भावः आगतः। इदानीं दृश्याः न सन्ति, परन्तु साक्षी इत्युक्ते किं? तदानीं साक्षी इत्युक्ते अहं तु असंगः एव। तदेव साक्षी स्वयं कथमस्ति? असंगः। यदि साक्षी असंगः न भवति तर्हि दृश्यं दृष्ट्वा दृश्यस्य धर्माः साक्षिणी आगच्छन्ति। अहं यदि असंगः नास्मि तर्हि मम पुरतः यदि कश्चन आगत्य किंचित अपशब्दं वदति तर्हि मम मनसि कोपः भवेत्, क्रोधः भवेत्। यदि अहं साक्षी अस्मि तर्हि किमस्ति? यथा कश्चन पशुः अथवा शुनकः यथा शब्दं करोति, पशुः यथा शब्दं करोति, तथैव एकः मनुष्यः अपि शब्दं करोति। बहवः व्यवहाराः मम पुरतः यथा सन्ति तथैव एषः अपि व्यवहारः अस्ति। कश्चन किमपि आगत्य उक्त्वा गच्छति,
एवमेव अभवत् व्यवहारः। अतः किमस्ति, तस्य व्यवहारस्य अहं केवलं द्रष्टा, न तु सः व्यवहारः मया सह संगं प्राप्नोति। अतः असंगता। एवं यदा यदा ध्यानावस्थायां स्वविषये स्वस्वरूप विषये एव चिन्तनं क्रियते, तदर्थं शब्दसाहाय्येन स्वरूपस्मारणं क्रियते। असंगोऽहं सच्चिदानन्दस्वरूपोऽहं स्वप्रभः इत्युक्ते अहं स्वयं ज्योतिः। मम कृते अन्य ज्योतेः आवश्यकता न भवति, अन्या काचित् ज्योतिः नापेक्षिता। अहं स्वप्रकाश रूपः अस्मि। अर्थात अहं सर्वज्ञः। सर्वज्ञः अपि यदा उच्यते तदापि द्वैतान्तर्गतमेव अस्ति। सर्वज्ञः तदपेक्षया ज्ञानस्वरूपः। एवं एते सर्वे ये शब्दाः सन्ति, ते शब्दाः एतेषां शब्दानां माध्यमेन ध्याने यदा अस्माभिः स्वरूपावस्थानं प्राप्यते, स्वरूपावस्थाने स्थितिं प्राप्तुम् अस्माभिः प्रयत्नः क्रियते, तदानीम् एतत् ध्यानम् उच्यते। अर्थात समाधेः अयं प्रकारः उच्यते हृदय देशे कृतः प्रयत्नः अयं शब्दानुविद्धः समाधिः इति। अत्र समाधिद्वयस्य विषये अस्माभिः स्मरणीयं। प्रथमः समाधिः इत्युक्ते जगतः सर्वे विषयाः सन्ति, नेत्रे निमील्य अपि अन्तः विचाराः आगच्छन्ति। यदा यदा विचाराः आगच्छन्ति तदा तेषां विचाराणाम् अहं साक्षी अस्मि। अहं साक्षी अस्मि इत्युक्ते यथा कोर्ट केस इत्यादिकं भवति, तत्र कश्चन साक्षी इति यदा उच्यते तदा सः साक्षी इत्युक्ते पक्षद्वये स्पष्टतया एकम् अपि पक्षं न गृह्णाति, द्वयोर्मध्ये तटस्थतया तिष्ठति, तदा एव सः साक्षी। एवमेव एते सर्वे विषयाः, एतानि दृश्यानि सर्वाणि यानि अपि मनसि उद्भूतानि, चित्ते उद्भूतानि, जागृतानि, तेषां सर्वेषां विषयाणाम् अहं तटस्थतया साक्षी अस्मि। इत्युक्ते तेषां प्रभावः मयि नास्ति इति, सः एव साक्षी। अयं साक्षी एव, तस्मात् कूटस्थः इति उच्यते। कूटस्थः इत्युक्ते कूटवत् तिष्ठति, न तस्मिन् विकारः भवति। यथा यत्र यत्र यन्त्रागारेषु लौहादिकार्येषु आकारः दीयते, तत्र आकारं दातुं लौहस्य एव एकः कूटः भवति। इदानीं तु फैक्ट्रीस् सर्वं भवन्ति, अतः वयं तावत् द्रष्टुं न गच्छामः। परं ग्रामेषु लोहकारः कश्चन यदा भवति तदा तत्र यत्र सः एतत् कार्यं करोति तत्र एका आणिः, कीलः तत्र स्थापितः भवति। तत्र तस्मिन्नेव स्थापयित्वा मुद्गरेण आकारं प्रकारं लौहस्य उपरि ददाति। तत्र यस्य उपरि यत्र स्थापयित्वा ताडनं क्रियते, यत् स्थापयित्वा ताडनं क्रियते तस्मिन् विकारः भवति, परन्तु यस्मिन् स्थापयित्वा ताडनं क्रियते तत् तथैव तिष्ठति, तदेव उच्यते कूटः इति। अतः तस्य नाम एव कूटः, कूटवत् तिष्ठति। एवमेव चैतन्यम् एतद् साक्षित्वेन यदा उच्यते तदा कूटवत् तिष्ठति इत्युक्ते तस्मिन् साक्षिणि विषयाणां प्रभावाः, धर्माः ये सन्ति तेषां प्रभावः तस्मिन् साक्षिणि न भवति।
अतः अयम साक्षी अहमेव अस्मि, यतोहि अहमेव पश्यन् अस्मि। साक्षिणः स्वरूपं किमस्ति इत्युक्ते ब्रह्मणः परमात्मनः स्वरूपं किमस्ति इति स्वरूपं यदा चिन्तयामः तदा वस्तुतः तु असंगः स्वरूपः एव अस्ति। अतः अहम् असंगः। एवं अद्वयः एकः एवं एव निरन्तरं चिन्तनं करणीयं भवति। परन्तु अत्र चिन्तनं किमस्ति? असंगः, अद्वयः, सच्चिदानन्दस्वरूपः अथवा सत्स्वरूपः, आनन्दस्वरूपः, चित्स्वरूपः इत्यादि शब्दानां सहयोगेन चिन्तनं भवति तस्मिन् समये। अतः अयं समाधिः अस्ति तु सविकल्पकः एव, यतोहि विकल्पेषु एव अत्र चिन्तनम् इत्यादिकं सर्वं विकल्पान्तर्गतमेव अस्ति। अतः सविकल्पकः अयं समाधिः शब्दानुविद्धः इति उच्यते। आहत्य नेत्रे निमील्य स्वरूप विषये स्थितिः। स्वरूप विषय इत्युक्ते यदा यदा स्वरूपतः बहिर्गमनं भवति, यदा मनः बुद्धिः बाह्य विषयम् अधिगृह्णाति तदानीम् अनुक्षणमेव चिन्तनीयम् अहं कः इति। स्वरूपस्य बोधः। अतः असंगोऽहम्। किञ्चित् कालं स्थितः अस्ति, मनसि अन्ये केऽपि विचाराः न सन्ति। पुनः कश्चन विचारः आगच्छति, कश्चन संकल्पः विकल्पः आगच्छति। तस्मिन् समये अद्वयोऽहम्। जगतः विषये विचारः अस्ति, अद्वयः। पुनः कश्चन विचारः आगच्छति, वस्तूनां विचारः आगच्छति, किमपि आवश्यकं प्राप्तव्यं कर्तव्यम् इति आगच्छति, तदा अक्रियोऽहम्, अर्थात् नाहं कर्ता। भोग विषय विचारः आगच्छति, अभोक्ता अहम्। यः कश्चन विचारः आगच्छति तस्य विचारस्य अनुक्षणमेव निष्कासनं करणीयं भवति शब्दद्वारा, स्वरूपबोधद्वारा। अहं तथा नास्मि इति, न अहं तथा, न अहं तथा इति क्रियते। एवं एषः अयं समाधिः शब्दानुविद्धः सविकल्पक समाधिः हृद्देशे इति उच्यते, हृदय भागे। इदानीं समाधिद्वयं निर्दिष्टं। समाधिद्वयम् एतद्यदस्ति। तस्मात् इत्युक्ते आदौ चित्तेषु जायमानाः ये विषयाः तान् विषयान् सर्वान् तेषां विषयानाम् अहं साक्षी इति रूपेण चिन्तनं कृतम्। अनन्तरं द्वितीये स्तरे अहं साक्षी स्वयं साक्षात् अद्वयः सच्चिदानंद स्वरूपः असंगः स्वप्रभः इति चिन्तितम्। इदानीम् एतद् यत् द्वयं चिन्तितं तद्द्वयम् इत्युक्ते इदानीं स्थितिः कथम् अस्ति? ध्यानस्य क्रिया प्रचलति। इत्युक्ते अहं ध्यानं करोमि इति अस्ति खलु। ध्यानसमये एव चिन्त्यते, अतः ध्यानं कुर्वन्नस्मि। यदा ध्यानं कुर्वन्नस्मि तर्हि ध्येयः कः अस्ति? आत्मस्वरूपमेव। आत्मस्वरूपः एव ध्येयः अस्ति, चैतन्यं ब्रह्म तदेव, यस्य कृते आदौ साक्षी इति चिन्तितम्। अनन्तरं सः साक्षी इत्युक्ते असंगः इति, अद्वयः इति, स्वप्रभः इति। एवं एतत् चैतन्यं ब्रह्म एव ध्येयत्वेन अस्ति। अतः ध्यान इति क्रिया
क्रियायाः कर्म अभवत् ध्येयम् तस्य कर्ता अहम्। अतः अत्र त्रयः प्राप्ताः। ध्याता प्राप्तं किल, अहं ध्याता, अनन्तरं ध्यानम् इत्युक्ते ध्येयं प्राप्तम्, अनन्तरं तद् ध्यानमिति क्रिया, अन्यथा ध्याता ध्यानं ध्येयम्, ध्याता ध्यानं ध्येयम्, एतदेव उच्यते त्रिपुटी। अर्थात एकैकं पुटं, ध्यातृपुटं पुटं, ध्येयपुटं, ध्यानपुटं, एतत्त्रयमपि त्यक्तव्यम्। इत्युक्ते किं भवति, ध्यानम् इति क्रिया इति गच्छति, यतो हि साक्षित्वेन अहं स्थितः, तत्र अहं साक्षी साक्षी इति एतद् यदासीत् तत्रापि स्वरूपचिन्तनं कृतं। यदा स्वरूपस्थितिः अभवत् अहं कः इति, अतः अहं यदा अक्रियः तदा सर्वाः क्रियाः गताः, सर्वाणि कर्माणि गतानि। अहमेव अद्वयः, तदा ध्यानस्य अन्यः विषयः नास्ति। अन्यः विषयः चेत् तदेकम् अहमेकम्, इदानीम् अहमेव केवलम् अद्वयः, अन्यः विषयः अपि नास्ति। अन्यत् साधनमपि किमपि न अपेक्षते, यतो हि अहमेव स्वप्रभः, सर्वसाधन निरपेक्षः। मयि कापि अपूर्णता नास्ति, अहं पूर्णः अस्मि। अतः तदेतद् आत्मतत्त्वं प्रति यदा स्थितिः भवति, अनन्तरं चिन्तनमपि समाप्तं भवति। यदा चिन्तनं समाप्तं भवति, चिन्तनस्य समाप्तिः भवति, तदा किम् अवशिष्यते, अहम् इति अवशिष्यते। अहं यदा अवशिष्यते तदा तस्मिन् समये न किमपि कष्टं न किमपि दुःखं स्वरूपे नास्ति एव, न कस्यापि विचारः किमपि नास्ति। परन्तु आनंद सागरे स्थितिः भवति, अतः आनन्दः भवति। बहवः ध्यानानन्तरं बहु प्रसन्नाः भवन्ति, यतो हि तस्याः प्रसन्नतायाः रसः प्राप्यते। अतः स्वस्य एव आनंद स्वरूपस्य बोधः यदा भवति तदा रसः प्राप्यते। तावदेव न, रसः तु कदाचित् ध्यान समये किंचित् प्रकाशः दृश्यते, तदानीमपि रसः प्राप्यते। अतः प्रकाशः दृष्टः, किंचित् नेत्रे निमील्य प्रकाशः दृष्टः, ओ सम्यक् प्रकाशः इति, तस्मिन् समये बहु प्रसन्नता तस्य, तदा तदेव प्रकाशं द्रष्टुं प्रयासं करोति। कदाचित् प्रकाशस्य वर्णपरिवर्तनं, नीलवर्णः, पीतवर्णः, ताम्रवर्णः, स्वर्णवर्णः इति आगच्छति। अतः तस्मिन् सः सम्यक् रसं प्राप्नोति, आनन्दं प्राप्नोति। यदा आनन्दं प्राप्नोति तदा तस्य ध्यानस्य प्रगतिः तत्रैव समाप्ता भवति। ध्यान समये एवं यदा स्थितिः आगच्छति तदा कदाचित् सिद्धिरपि आगच्छति, सिद्धयः आगच्छन्ति। अतः सिद्धयः यदा आगच्छन्ति तदा किं भवति, यदा सः किमपि वदति, कश्चन आगत्य वदति बहु कष्टम् अस्ति, रोदनं करोति, अतः अस्तु गच्छतु, भवतः पुत्रः भविष्यति। पुत्रः भविष्यति, पुत्रः जातः, परन्तु सिद्धिः तस्य एवमेव निर्गच्छति। अनन्तरं
जनाः बहवः आगत्य प्रणामं कुर्वन्ति, चरणस्पर्शं कुर्वन्ति, बहु प्रसन्नः भवति। साधना गता, समाप्ता, ध्यानं समाप्तम्, इदानीं चमत्कारस्य आरम्भः अभवत्। अतः अस्माकं सर्वेषां जीवने बहु शीघ्रम् आगच्छति एतत्। तस्मात् ईश्वरः शीघ्रमेव दूरमपि गच्छति, बहवः चमत्कारिणः भवन्ति। अतः सर्वसिद्धितः सर्वचमत्कारेभ्यः एतत् सर्वं रसः एव अस्ति, एतेभ्यः सर्वेभ्यः रसेभ्यः दूरं गन्तव्यं भवति। एतत्तु एकं, कदाचित् एतान् विषयान् न चिन्तयामश्चेदपि मनसि तस्मिन् समये महती प्रफुल्लता प्राप्यते, महान् सन्तोषः भवति। सः सन्तोषः रसः आत्मरसः अस्ति। अतः तदर्थं तत् निर्देष्टुं वदति, तदात्मरसं रसं प्राप्नोति। परन्तु सः आत्मरसः यदा केवलम् आत्ममात्रमेव तिष्ठति, तस्य रसस्य अनुभूतिरिव न भवति। यतः अनुभूतिः करोति चेत् अनुभोक्ता भवति, तत्र अनुभोक्तृत्वम् अपि न तिष्ठति, तत्र केवलम् अहमेव इति तिष्ठति। सा अवस्था यदा आगच्छति तदा सा अवस्था निर्विकल्पकावस्था भवति, यस्मिन् अनुभूति सदृश विकल्पः अपि न भवति। अतः बहुवारं दृष्टान्तेन वदामि। रात्रौ प्रकाशितः दीपः, अंधकारे स्थापितः दीपः रात्रौ प्रकाशं करोति। प्रातः यदा सूर्योदयः भवति, अंधकारः निर्गच्छति, प्रकाशितः दीपः तदानीं न दृश्यते। कदाचित् पश्यामः दीपः ज्वलति, परन्तु तस्य दीपस्य प्रकाशस्य तत्र अन्वेषणं कुर्मः चेत् रात्रौ यथा तस्मिन् प्रकाशः तत्र समीपे दृश्यते स्म तथा न दृश्यते, यतोहि दीपस्य सः प्रकाशः महाप्रकाशे लयं प्राप्नोति। दीपः नास्ति इति न, प्रकाशः नास्ति इति न, लयं प्राप्नोति। यदा लयं प्राप्नोति तदा दीपस्य प्रकाशः इति पृथक् न भवति, तदा केवलं महाप्रकाशः एव भवति। तद्वत् ब्रह्माकार वृत्तिः अपि लयं प्राप्नोति, तदा वृत्ति वृत्ति इति न तिष्ठति, तदा केवलं ब्रह्ममात्रमेव भवति। सा स्थिति एव निर्विकल्पक अवस्था भवति, अर्थात निर्विकल्पक समाधि इति उच्यते। तदेव तद विषये अग्रिम श्लोक द्वारा वर्णनं करोति। तृतीयस्य समाधेः वर्णनमस्ति। श्लोकं पश्यामः। स्वानुभूतिरसावेशात् दृश्य शब्दावुपेक्ष्य तु दृश्यतानुपेक्षितु निर्विकल्पः समाधिः स्यात्। निवातस्थितदीपवत् स्वानुभूतिरसावेशात् दृश्य शब्दौ उपेक्ष्य तु निर्विकल्पः समाधिः स्यात् निवातस्थितदीपवत्। स्वानुभूतिरसावेशात् दृश्य शब्दौ तु उपेक्ष्य। निवातस्थितदीपवत् निर्विकल्पः समाधिः स्यात् इति अन्वयः। स्वानुभूतिरसावेशात् अर्थात स्व अनुभूति स्वानुभूति, स्वात्मभूति
अर्थात स्वस्य असंगात्म स्वरूपानुभूति ही सच्चिदानंद आत्मानुभूति ही स्वप्रभत्व स्वयं ज्योतित्व इत्यात्मभूति ही आत्मानुभूति ही अद्वय आत्मस्वरूपानुबोध आत्मानुभूति ही इति यदा एषा आत्मानुभूति कदा प्राप्यते दृश्य शब्दौ उपेक्ष्य इत्युक्ते दृश्यानाम उपेक्षा क्रियते दृश्यानाम उपेक्षा कथं क्रियते अहम साक्षी इति भावेन दृश्यानाम उपेक्षा कृता इदानीं साक्षी इति यदा अवतिष्ठते तदा अहमसंगः अहमद्वयः इति शब्दाः सन्ति इदानीम् असंगत्वादि शब्दानामपि उपेक्षा क्रियते इत्युक्ते पूर्वम् अहं कः इति स्मरणस्य आवश्यकता भवति स्म अथवा स्वस्य कृते एव स्मारणस्य आवश्यकता भवति स्म अनन्तरं स्थिति का अभवत् स्मारणस्य आवश्यकता नास्ति उदाहरणं यथा बहु संस्कारात् दृढ़ संस्कारात् तत्र स्मरणस्य आवश्यकता न भवति यथा अहं पुरुषः इति स्मरणस्य आवश्यकता भवति अरे अहं पुरुषः अस्मि भोः इति कदापि स्मरणीयं भवति अहं स्त्री इति स्मरणस्य आवश्यकता भवति तथैव ब्राह्मणः क्षत्रियः इति स्मरणस्य आवश्यकता भवति किञ्चिदपि नास्ति शब्दं श्रुत्वा कलहं कुर्वन्ति मामेवम् उक्तवान् इति अहं न तथा अहं क्षत्रियः अस्मि सोढुं न शक्नोमि इत्युक्ते यथा एषा स्थितिः अस्ति इतोपि उत्तम स्थिति तत्र भवति स्मरणस्य आवश्यकता न भवति इत्युक्ते तत्र एते दृश्यादयः तथा न आगच्छन्ति न पीडयन्ति स्वरूपबोधः एव सदा सर्वदा अतः सः समदर्शनः भवति एवं यदा स्थितिः आगच्छति एषा स्थितिः कथम् आगच्छति एवमेव सहजतया नागच्छति स्वानुभूतेः रस कारणात् रस आवेशात् अर्थात यदा स्वस्य अनुभूतिः भवति स्वस्य साक्षात्कारं करोति अहम् इति स्वरूपस्य पूर्वम् असंगः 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 इति वक्तव्यं भवति स्म इदानीम् असंगत्वं स्वयमेव प्रकटितमस्ति तस्य एवं तस्य स्वस्वरूपस्य यः बोधः अस्ति तस्य बोधस्य इदानीम् अनुभूतिरपि अस्ति साक्षात्कारः अपि अस्ति अतः तस्मात् साक्षात्कारात् रसावेशात् आनंद स्वानुभूति रसः यः आगच्छति तस्य आवेशात् किं भविष्यति एते द्वे अपि इत्युक्ते विषय रूपेण साक्षित्वेन अथवा दृश्यत्वेन यत्किमपि आसीत् तत्सर्वम् इदानीं गतं तस्य उपेक्षा भवति वयं जानीमः यस्य आधिक्यं भवति तदेव तिष्ठति यत् न्यूनं भवति तद् गच्छति अतः स्वरूपस्य साक्षात्कारः यदा कृतः तदा तत्र तस्मिन् स्वरूपे आरोपाः ये आसन् ते सर्वे गताः यथा सिंहशावकस्य वार्ता आगच्छति कश्चन सिंहशावकः सः अजासु मेषेषु जीवति स्म कश्चन सिंहः एकवारं तं दृष्टवान् अरे अयं तु अस्मत्कुलीयः अस्ति कथम् अजानां मध्ये वर्तते इति अन्ततो गत्वा सः तं गृह्णाति कथम् एतेषां मध्ये एते तु अस्माकम् आहारः भवन्ति तत्र भवान् तिष्ठति इति
तदा नाहं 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 नाहम् इति वदति। अन्ततो गत्वा तं स्वीकृत्य जलं दर्शयति, तडागसमीपं गत्वा अनन्तरं मुखं पश्यतु, आं मुखे तु समानता अस्ति, इदानीं पश्यतु, शब्दं करोतु, शब्देपि समानता अस्ति, भवान् कः इति। यदा सः स्वरूपबोधं प्राप्नोति अनन्तरं पुनः अजानां कृते अहम् अजा इति भवति, पूर्वम् अजा अजा इत्येव आसीत्, इदानीम् अजा इति भवति नैव। सिंहः एकवारं स्वरूपबोधः भवति, अनन्तरं पुनः तस्य स्वरूपस्य विस्मरणं न भवत्येव। अतः किं भवति, तदा अनात्मस्वरूप विस्मरणं गमनं निष्कासनमेव भवति। एवं स्थितिः तस्य प्राप्यते। यदा एवं स्थितिः प्राप्यते, समाधि अवस्थायाम् एवं यदा स्थितः अस्ति नेत्रे निमील्य, तदा अयं समाधिः तस्य निर्विकल्पक समाधिः उच्यते। एषः समाधिः कीदृशः अस्ति, निवात स्थित दीपवत्। यथा यत्र वायोः प्रभावः न भवति तादृश स्थाने प्रज्वालितः दीपः सिक्थवर्तिका वा यदा भवति, तदा सः दीपः, दीपस्य सा ज्योतिः न तु इंगते, एवमेव तिष्ठति। तद्वत् विषयाणाम् इदानीम् आक्रमणं प्रभावः गमनागमनं नास्ति, केवलम् अर्थात् विषयाः आगच्छन्ति चेत् स्मरणं करणीयं भवति। किं स्मारणीयम्, अरे भो भवान् असङ्गः अस्ति इति। इदानीं स्वरूपस्थितिः अस्ति, विषयाणाम् आवागमनं नास्ति, अतः असङ्गः अस्ति, स्मारणस्य आवश्यकता नास्ति। एषा स्थितिः भवति, सा स्थितिः एव उच्यते तत्र निवातवत् दीपवत्, निवात दीपवत् स्थितिः। तत्र किञ्चिदपि वृत्तिः अथवा वृत्तीनां गमनागमनं किमपि नास्ति, एका एव स्थितिः वर्तते। अतः एषा अवस्था निर्विकल्पक समाधि अवस्था इति उच्यते। अयं समाधि निर्विकल्पकः समाधि इति उच्यते। एवं समाधित्रयम् अत्र निर्दिष्टं। कुत्र, हृदय देशे। हृदय देशे प्रथमः समाधिः शब्दानुविद्धः दृश्यानुविद्धः समाधिः, द्वितीयः शब्दानुविद्धः समाधिः, तृतीयः दृश्य शब्दौ उपेक्ष्य तृतीयः समाधिः अस्ति निर्विकल्पक समाधि, अर्थात सर्ववृत्तीनाम् अभावः यत्र भवति। एवं समाधित्रयम्, समाधित्रयम् इति उक्तम्। कुत्र, हृदय देशे। एवमेव बाह्य देशे अपि आचार्यः सूचयिष्यति, अनन्तरं द्रक्ष्यामः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरि ओम श्री गुरुभ्यो नमः। हरि ओम। नमो नमः स्वामी जी। धन्यवाद स्वामी प्रणमामि। ओम धन्यवादः स्वामी। स्वामी धन्यवादः। प्रश्नं प्रष्टुं शक्यते वा? पृच्छतु। आम्, एकवारं निर्विकल्पकः समाधिः भवति चेत् तत्र गमनम् आगमनं बहिर्गमनम् इति न भवति एव इति उक्तं खलु? तर्हि सः जीवन्मुक्तः भवति वा तदनन्तरं? जीवन्मुक्तः भवत्येव, परन्तु समाधि अपि द्रष्टव्या भवति। सः समाधि ततः व्युत्थानमस्ति वा अथवा समाधौ एव स्थितिः अस्ति। नेत्रे निमील्य उपविष्टः एषा स्थितिः प्राप्ता, अनन्तरं दिनानि गच्छन्ति, कदाचित् मासाः गच्छन्ति, केषाञ्चन वर्षाणि अपि गच्छन्ति, केषाञ्चन युगपरिवर्तनमपि भवति।
परंतु मध्ये यदा उत्तिष्ठति तदा व्युत्थानम् इति उच्यते। अतः यदा व्युत्थानं भवति, व्युत्थानं यदा भवति तदा तस्य अवस्था सा, इत्युक्ते यदा उत्तिष्ठति, विचरति, वनं गच्छति, किमपि जलं पिबति, तादृश व्यवहारं करोति, देहव्यवहारः अस्ति, परन्तु तस्य अवस्था तु जीवन्मुक्तता एव अस्ति। अतः जीवन्मुक्तः। एवमेव कदाचित् समाधौ नास्ति, किंचित् वा समाधि अथवा आत्मसाक्षात्कारः तस्य अभवत्, परन्तु तस्मिन्नेव सः पुनः नेत्रे निमील्येव स्थितवान् इति नासीत्, अस्ति, व्यवहरति। भगवद्गीतायां यस्य कृते उक्तं भवति, यस्य लक्षणानि दत्तानि भवन्ति, सः अपि जीवन्मुक्तः एव भवति, यतोहि स्वरूपबोध अनुसारमेव तस्य जीवनम् अस्ति। कदाचित् किंचित् किमपि कर्म करोति चेदपि तस्य कर्मणः फलं तस्य कृते नास्ति एव। आगतम् ईश्वरस्य आदेशः एव कुर्वन् भवति, गच्छति, लोकहितार्थं करोति, लोककल्याणार्थं करोति। कर्म सिद्धं चेत् सम्यक्, न सिद्धं चेदपि सम्यक् एव, तस्य कृते किमपि नास्ति। अतः एतदर्थमेव उच्यते, तादृश ज्ञानिनां विषये वक्तुं बहु कष्टं भवति। परन्तु शास्त्रेषु यदा समाधि अवस्थायां वसिष्ठादयः ऋषयः इति वयं पठामः तान्, अतः तया दृष्ट्या चेत् समाधितः व्युत्थानं यदा भवति तदा व्युत्थाने अनन्तरं व्यवहारः, परन्तु पुनः यदा कदापि पुनः समाधिं गन्तुं शक्नोति सः। अतः समाधि विषये एवं चिन्तनीयं भवति, समाधिः अनन्तरं जीवनम्। साक्षात्कृत पुरुषस्य इत्युक्ते आत्मसाक्षात्कृतः यः पुरुषः, एक क्षणस्य कृते अपि आत्मसाक्षात्कृतः पुरुषः चेत् तस्य जीवन्मुक्तता अवस्था भवति। आत्मसाक्षात्कारः इत्युक्ते अहं कः इति स्पष्टबोधः। उदाहरणतः देह साक्षात्कारः अस्ति सर्वेषां। कथमिति? अहं सोनाली, देह साक्षात्कारः अस्ति, देहमधिकृत्य सर्वेपि जानन्ति। एवं आत्मसाक्षात्कारः यत्र देहेन्द्रियरहितं तस्य बोधः इति। तद् बहु कष्टं स्वामीजी तादृश अनुभवः। बहूनां जन्मनां संस्कारः अस्ति, अहं स्त्री, अहं पुरुषः, अहं माता, अहं पिता इति खलु। बहूनां जन्मनाम् इत्युक्ते अद्य एतत् अहं वदन्नस्मि, भवन्तः शृण्वन्तः सन्ति, अर्थात् एतावत् पर्यन्तं वयं सृष्टेः आरम्भतः यात्रायां स्मः। यदा आरभ्य सृष्टिः अस्ति, युगे यदा आरभ्य अस्माकम् उपाधित्वेन प्रवेशः अभवत्, तदा आरभ्य वयं स्मः। दीर्घमायुष्यम्। यदा अस्माकं साक्षात्कारः तादृशः भविष्यति तदा पुनः अत्र श्रोतुं न भविष्यामः। इत्युक्ते देहत्यागानन्तरं पुनः देहस्य प्राप्तिः नास्ति। अतः यावत् कालपर्यन्तं देह प्राप्ति अस्ति तावत् कालपर्यन्तं चिन्तनीयम्, इतोपि अहं मुक्तः न अभवम्। परन्तु प्रयासः अस्ति। प्रयासकारणात् अद्य न चेत् श्वः, एतस्मिन् जन्मनि न चेत् अग्रिमजन्म समये निश्चयेन पुनः देह प्राप्ति समस्या गमिष्यति। अतः किमपि व्यर्थं नास्ति, निरर्थकं नास्ति। सर्वः अपि प्रयासः फलं स्थापयति, अन्ततो गत्वा परिणामं जनयति। फोकट नास्ति। धन्यवादः स्वामीजी। समाधि
इदानीं नियतरूपेण नियमितसमये समाधिं गत्वा समाधौ स्थित्वा नियतसमये बहिः आगन्तुम् एवमेव भवितुम् अर्हति वा? एवं त्रिपुटीज्ञानं प्राप्य तदनन्तरमपि समाधौ स्थित्वा नियमितसमये तत्र भवति, तदनन्तरं बहिः आगच्छति, सामान्यं व्यवहरति, पुनः नियमितसमये तत्र गच्छति, एवं ध्यानं करोति, एवम् अपि भवितुम् अर्हति वा? तादृशं प्रारब्धं कारयति। यदि प्रारब्धं तादृशमस्ति, प्रबल प्रारब्धमस्ति, किमपि भोक्तव्यमस्ति अथवा कस्यापि कृते करणीयमस्ति, तदा अनुक्षणं नेत्रे उद्घाट्य कार्ये प्रवृत्तः भविष्यति। यदि तस्य तादृशं प्रारब्धं नास्ति, इदानीम् एषा स्थितिः अस्ति, उपविशति। प्रातः जागरणं भवति खलु सर्वेषां। यथा प्रातः जागरणं भवति तथैव समाधितः उत्थानम् इति चिन्तयतु, तदेव समाधिः इति न वदामि। बहवः वदन्ति इदानीं समाधिं गच्छामि, रात्रौ निद्रार्थं गच्छन्ति, इदानीम् अहं समाधिं गच्छामि, यतोहि तस्य समाधिरेव अस्ति। तस्मिन् समये अहं साक्षी अस्मि इति भवति। यदि स्वप्नः आगच्छति चेत् अहं स्वप्नं पश्यामि, साक्षी भवति। यदि स्वप्नः अपि नास्ति, किमपि नास्ति, गाढनिद्रा अस्ति, सम्यक् सुषुप्तिः अस्ति, तदानीं तस्य समाधिरेव अस्ति। अतः निद्रायां समाधौ बहु भेदः नास्ति, किञ्चित् भेदः अस्ति। निद्रायाम् अहम् इति बोधः तत्र न तिष्ठति, अहम् इति तत्र बोधः न भवति, अहं ब्रह्मास्मि इति बोधः नास्ति। यदि तत्र स्वरूपबोधः भवति तर्हि जागरणानन्तरं पुनः तस्य वृथा कर्मसु प्रवृत्तिः न भवेत्, स्वरूपबोधः नास्ति। परन्तु समाधौ तस्य स्वरूपबोधः अस्ति, निद्रायां नास्ति। निद्रा समाधिः द्वयोः मध्ये बहु भेदः नास्ति। निद्रायामपि इन्द्रियाणि सर्वाणि किमपि कुर्वन्ति नैव। चित्तस्य चित्तकाः दृश्याः केचन आगच्छन्ति नैव। अहं कः इति स्मरणस्य आवश्यकता भवति नैव। अहमसङ्गः, असङ्गोऽहम्, असङ्गोऽहम् इति वक्तव्यं भवति। नाहम् इन्द्रियाणि, नाहं मनः, नाहं बुद्धिः इति वक्तव्यं भवति नैव, यतोहि सर्वं लयं प्राप्नोति। समाधौ अपि सर्वेषां लयं भवति, परन्तु समाधौ स्वरूपावस्थानस्थितिः भवति, ब्रह्मात्मनि भवति, निद्रा न भवति। निद्रायां यत् यत् भवति तत्सर्वम् अत्र अस्ति, परन्तु निद्रा नास्ति। अतः निद्रा अनन्तरं जागरणं कृत्वा पुनः व्यवहारं करोति। समाधि अनन्तरं यदि व्युत्थानं करोति तर्हि व्युत्थानानन्तरं पुनः तस्य तथा व्यवहारः न भविष्यति। परन्तु यदि किमपि प्रारब्धम् अस्ति, विशिष्टं कर्म अस्ति, तेन कुत्रचित् हस्ताक्षरं करणीयमस्ति तर्हि करिष्यति। परं हस्ताक्षरं कुर्वन्नपि सः जानाति अहं किमपि कुर्वन् नास्मि इति। देहत्यागानन्तरं पुनः जन्म तस्य न भविष्यति, पुनर्देहप्राप्ति न भविष्यति। अस्तु, धन्यवादः स्वामी। प्रणमामि स्वामिन्।
धन्यवादः। प्रणमामि स्वामी। धन्यवादः। शुभदिनम्।